పెట్టారు కదా అని నొప్పి పెడుతుందేమో అని అన్నాను. అదే మీరు ఒక పని చెప్పారు, నేను 2 పనులు చేశాను. అయితే ఇంతకు వాళ్ళకి అందరికీ రొట్టెలే వచ్చాయి, రొట్టెలే తిన్నాను. 3, 4 రొట్టెలు తిన్నాను. ఆయనకి అన్నం పెట్టదన్నా నేను, మీరు ధైర్యంగా పెట్టు. వాళ్ళకి ఏ భయం శృంగేరి స్వామిన ఆగతవాన్ ఆచార్య ఆగత్ అత్ర నాగతాః కాకినాడ ప్రతివా రాజమండ్రి ప్రతివా రాజమండ్రి ప్రతి ఆగताः स्वामिनः वदन्तु वो क्रिया किंतु करने तो भी थोड़ा अनुवर्तन होगा। ऑफ करने के लिए ऑफ हुआ और वो जा रहा है। ऑफ किया। हरि ओम वत्सा। नमस्कार आचार्य। तस्मिन् वने संयमिनां मुनीनां तपस्समाधेः प्रतिकूलवर्ती तपस्समाधेः प्रतिकूलवर्ती संकल्पयोने अभिमानभूतम् आत्मानमाधाय मधुर्जृम्भे मधुः जजृम्भे वसन्तः जजृम्भे वसन्तः भवत् भगिनी वसन्ता सम्यक् विजृम्भणं कृतवती वसन्तः वसन्तकालः विजृम्भणं कृतवान् वसन्त ऋतुः आगतः शिवस्य तपोभङ्गार्थम् संयमिनां मुनीनां तपस्समाधेः प्रतिकूलवर्ती मन्मथस्य मधोः वसन्तस्य स्वभावः कः इत्युक्ते संयमिनां मुनीनां तपस्समाधेः प्रतिकूलवर्ती। संयमिनः ये मुनयः सन्ति संयमवन्तः इंद्रिय निग्रहवन्तः ऋषयः तेषां तपस्समाधेः तपोभङ्गस्य प्रतिकूलवर्ती प्रतिकूलं करोति। तपस्समाधि तपस्सी एकाग्रता तपस्सी एकाग्रतायाः प्रतिकूलवर्ती व्यतिरेकं करोति। संकल्पयोनिः संकल्पः चित्तसंकल्पः एव योनिः कारणं यस्य सः संकल्पयोनेः योनिः तस्य संकल्पयोनेः मन्मथस्य किं कारणं संकल्प एव मन्मथस्य कारणं संगात् संजायते कामः इति संकल्पः नाम संगः वस्तु संगः इच्छा संगः एवं हरि ओम వచ్చే వదతు చెప్పండి ఎక్కడున్నారు భాగ్యనగరమా కొవ్వూరా ఎక్కడున్నావు చెప్పు భాగ్యనగరమా కొవ్వూరా భాగ్యనగరం కాదు కొవ్వూరే ఎవరది ఎవరు సంకల్పయోనేః సంకల్పః సంగః वस्तु संगः वस्तु संग एव योनिः कारणम्
कामः संगात् संजायते कामः। कामः अतः मन्मथः तस्य अभिमानभूतम् आत्मानमाधाय तस्य अभिमानभूतम् आत्मानम् अभिमानं गर्वभूतं निजस्वरूपम् आधाय मथस्य अभिमानभूतं निजस्वरूपम् आधाय मधुः जजृम्भे मधुः विजृम्भितवान्। जजृम्भे जृम्भणं प्राप्तवान्। इत्युक्ते कामोद्दीपन अनुकूलः अभवत्। मन्मथः कामोद्दीपन अनुकूलः अभवत् आचार्य। मन्मथः कामोद्दीप अनुकूलः अभवत् आचार्य। मन्मथः न वसन्तः कामोद्दीपनः अभवत्। वसन्तः आचार्य अत्र मुनिशब्दस्य ऋषिशब्दस्य अर्थम् एकमेव आचार्य, किञ्चित् भेदमस्ति वा? मुनिः ऋषिः। मुनिः तपस्वी, ऋषिः सर्वज्ञः। सर्वज्ञः ऋषिः। ऋषिः सर्वद्रष्टा सर्वज्ञः। सर्वद्रष्टा ऋषिः। नारद मुनि इति वदामः खलु आचार्य। नारद महर्षि इति उभयं वक्तुं शक्यते। यदा तपः करोति जपं करोति तदा नारदमुनिः। यदा सर्वज्ञः भवति, अभूतपूर्वं विषयं वदति, आगामि विषयं वदति, तदा नारद महर्षिः, नारद ऋषिः, देवर्षिः इत्यपि वदामः। आम् आचार्य। देवर्षिः इत्युक्ते नारदस्यैव प्रसिद्धिः। देवर्षिः आम् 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 आचार्य। अभूत् वा? आम् आम् आचार्य। अत्र व्याख्यानं पठामः आचार्य। तस्मिन् वने स्थान्वाश्रमे शिवाश्रमे शिवः तत्र तपः कृत्वा अस्ति खलु, तत् आश्रमे संयमिनां समाधिमतां मुनीनां तपस्समाधिमताम् इति मुनीनां तपस्समाधिः एकाग्रतां प्राप्तवतां मुनीनां तपसः समाधेः एकाग्रतायाः प्रतिकूलं वर्तत इति प्रतिकूलवर्ती विरोधी मधुः वसन्तः संकल्पयोनेः मनोभवस्य अभिमानभूतम् गर्वहेतुर्भूतम् इति अर्थः। गर्वहेतुर्भूतम् गर्वम् इति अस्ति वा आचार्य अत्र अर्थम्? अभिमानः इत्युक्ते गर्वम्। आम् आम् आम्। ओहो, गर्वः इत्युक्ते गर्वकारणभूतम् इत्यर्थः। गर्वकारणभूतम् अभवत् इति। ओहो, अभिमानभूतम् अभवत्। कार्यकारणयोरभेदो उपचारः। यथा एतत् सर्वं भवतः कृपा इति वदामः। एतद् गृहं भवतः कृपा, एतद् उद्योगः भवतः कृपा, एषः पुत्रः भवत्कृपा, एतद् पत्नी भवत्कृपा इति वदामः। कृपा पत्नी कथं भवति, कृपा पुत्रः कथं भवति, कृपा। अतः भगवत्कृपा साधनं, पुत्रादयः साध्यं, कार्यकारणयोः भगवत्कृपा साधनं, गृहं साध्यं भगवत्कृपा कारणं कष्टनिवारणं
कार्यं कार्यम् आम् तयोः अभेदः उच्यते ओहो कार्यकारणयोरभेदः कार्यकारणयोः अभेदः आम् आचार्य इదంతా మీ కురుపండి इति वदामः कुपण्डी इति वदामः एतत् इति तत्र वस्तु न कृपा न किन्तु तत् कारणं तत् कृपा एव कारणमिति इदं नाम कृपाद्वारा यत् लब्धं तत् कृपाद्वारा यत् लब्धं तत् कृपाद्वारा गृहं लब्धं कृपा गृहं कृपाद्वारा पत्नी लब्धा भवत्कृपा पत्नी कृपा पत्नी कृपाद्वारा पुत्रः लब्धः भवत्कृपा पुत्रः पुत्रम् एवम् उमा अत्यन्तं बुद्धिमती भवतः कृपा विभुः अपि बुद्धिमन्तः भवतः कृपा अतः बुद्धिमान् अतः भवतः कृपा आत्मा कार्यकारणयोः अभेदः उपचारः आत्मानं निजरूपम् आधाय सन्निधाय जजृम्भे प्रादुर्बभूव वसन्तधर्मान् प्रवर्तयामास इति अर्थः वसन्तधर्मान् कामं प्रेरितवान् इति तत्र मुनीनां तपस्समाधेः प्रतिकूलं वर्तते इति अत्र तत्र केवलं शिवः प्रति एव न मुनीनाः सर्वे प्रति अपि तत् प्रतिकूलवातावरणम् आगच्छति वसन्तकाले इति तादृशं कृतवान् अयं मुनीनां सामान्यवनम् इष्टं तत्र शृङ्गार अथवा अन्य स्त्री प्रीतिकर पुष्पाणि प्रीतिकर सुगन्धान् प्रसारयति तर्हि शृङ्गाररसस्य अनुकूलं करोति वसन्तः अनुकूलं करोति नाम शृङ्गाररसानुकूलं कृतवान् कामानुकूलं कृतवान् कामजनितं अन्यः एकं श्लोकं पठामः आचार्य समयम् अस्ति वा अस्ति मम वसन्तधर्मान् इदानीं वदति कुबेरगुप्तां दिशमुष्णरश्मौ गन्तुं प्रवृत्ते समयं विलङ्घ्य दिग्दक्षिणा गन्धवहं मुखेन वेलीकनिश्वासमिव उत्ससर्ज कुबेरगुप्तां दिशम् उत्तरदिशम् उष्णरसौ गन्तुं प्रवृत्ते सूर्यः उष्णरश्मिः सूर्यः उत्तरदिशां गन्तुं प्रवृत्तः समयं विलङ्घ्य इत्युक्ते सामान्यतः शिवः वसन्तः कदा भवति उत्तरे अयने उत्तरायणे उत्तरायणे भवति इति दक्षिणायने न भवति विवाहः दक्षिणायने तपः सर्वदापि भवति प्रथमं किं कृतवान् सूर्यं परिवर्तितवान् शीघ्रं उत्तरायणम् कारितवान् उत्तरायणं शीघ्रं कारितवान् इदानीं नवम्बर् मासे एव उत्तरायणं कारितवान् शीघ्रं कार्यं कर्तव्यं खलु शिवस्य शिवरात्र्यभ्यन्तरे श्री पार्वती परमेश्वरयोः विवाहः भवेत् विवाहः भवेत् पुत्रः अपि उत्पद्येत गर्भवती भवेत् इति
इति शीघ्रं वसन्तम् आगतवान् वसन्तकालम् कुबेरगुप्ताम् इत्युक्ते सूर्यः दिशां कुबेरगुप्तां दिशं नाम उत्तरां दिशम् उत्तरां दिशं कुबेरेण रक्षिता दिक् कुबेरेण उत्तरदिग्भागे कुबेरः इति उत्तरदिक् अधिपति उष्णरश्मिः नाम सूर्यः इदानीं किमभवत् समयं विलङ्घ्य गन्तुं प्रवृत्तः अभवत् सूर्यः विलङ्घ्य गन्तुं प्रवृत्तः जनवरी पर्यन्तं स्थातव्यं न न न न न न इदानीमेव कार्तिकमासे एव नवम्बर कार्तिकमासे एव भवति नवममासे एव नवममास एव नवम्बर दशममासमेव दशाम्बरम् अक्टोबरम् अक्टोबरम् अष्टमास एव सप्तमास एव सप्ताम्बरम् सप्ताम्बरं सेप्टेम्बर् अष्टाम्बरम् अक्टोबर् नवम्बरं नवम्बर् दशाम्बरं डिसेम्बर् अतः श्रावणमासः किं भवति अष्टाम्बरं षडम्बरं भवति श्रावणमासः आगस्ट् षडम्बरः चतुर्मास पञ्चममासः भवति पञ्चाम्बरं षडम्बरं न सप्ताम्बरं भवति सप्ताम्बरमासे भाद्रपदं भवति मार्च्तः गणनं करोतु मार्च् प्रथममासः मार्च् प्रथमम् एप्रिल् द्वितीयमासः मे तृतीयमासः तृतीयं जून् चतुर्थं जूलै श्रावणमासं पञ्चमम् आगस्ट् श्रावणभाद्रपद मिश्रितं किञ्चित् षट् मासं सेप्टेम्बर् मासं भाद्रपद मासम् आश्वयुजमपि किञ्चित् समयं विलम्ब्य दिग्दक्षिण गन्धवहं मुखेन गन्धवहं गन्धवनं दक्षिणादिक् किमभवत् सूर्यः समयं विलङ्घ्य उत्तरदिशं गन्तुम् इच्छति दक्षिणादिक् किं करोति मुखेन गन्धवहम् उत्ससर्ज अम्मय सूर्यः गतवान् उत्तरम् इति दक्षिणादिक् खाली अभवत् खाली अभवत् इति कृत्वा किञ्चित् श्वासं स्वीकरोति अम्मय इति श्वासमेव गन्धवहं वा आचार्य गन्धवहः नाम वायुः वायुं स्वीकरोति वायुं कथं निश्वासमिव व्यलीकनिश्वासं नाम असत्यविश्वासः निजविश्वासः न अम्मय सूर्युडु వెళ్ళిపోయాడు सूर्यः गतवान् इति वदामः खलु तत् व्यलीकनिश्वासः सहजविश्वासः कथं भवति सामान्यतः विश्रान्तिः भवति चेत् सहजविश्वासः सामान्यतः विश्रान्तिर्न भवति चेत् व्यलीकनिश्वासः व्यलीकनिश्वासमिव यदि स्वामिनः गताः शृङ्गेरी स्वामिनः ह्यः पर्यन्तम् आसन् चतुर्दिनानि तिष्ठन्ति इति आसन् अम्मय कार्यं समाप्तम्
कार्यं समाप्तम् अम्मया इति इति वदामः खलु। आम् तत् भवान् कथम् आचार्य वेलीकनिष्ठः दर्शनं कृतवान् वा आचार्य भवान् स्वामिनः दर्शनं कृतवान् ललितादित्यः अपि आगतवान् वा आगतवान् कार्यक्रमं कृतवान् अवधानं कृतवान् अवधानं कृतवान् वा अष्टावधानं वा आचार्य आमां कथम् अभवत् आचार्य सम्यक् अभवत् वा सर्वं सम्यगेव किन्तु मन्दं मन्दं किम् आचार्य ललितादित्यः शीघ्रं वेगेन न कृतवान् मन्दं कृतवान् मन्दं कृतवान् वा ललितादित्यः किमर्थम् आचार्य तत्र तत्र तदा 4 घण्टाः अभवन् आश्चर्यम् अस्ति आचार्य अहम् आश्चर्यं प्राप्तवान् ललितादित्यः बहु शीघ्रं कृतवान् बहु पूर्वं शीघ्रं कृतवान् शीघ्रं कृतवान् गरकपाटि नरसिंहराव महोदयः बहु शीघ्रं कृतवान् एवं न कर्तव्यमिति किमपि उक्तवान् एवं न कर्तव्यम् इति उक्तवान् वा गरिकपाटि नरसिंहराव अय्यो अतः तद् मनसि स्थापितवान् इति मन्ये अय्यो सर्वेपि सर्वेपि प्रतिकूलाः आसन् प्रतिकूलाः इत्युक्ते अयो नाभवत् अदे नाभवत् इति रसमयश्लोकान् रचितवान् किन्तु विलम्बः जातः अति आश्चर्यं प्राप्नुमः आचार्य अत एव बाल्ये साधारणतया अधिककीर्तिर्न भवेत् बाल्ये प्रोत्साहमात्रं भवेत् अधिककीर्तिर्भवति तर्हि स्वामिनः अपि प्रतीक्षां कृतवन्तः घण्टात्रयम् नाम 4 घण्टाः इत्युक्ते 5:15 इति उक्तं 9:15 सार्धनववादने समाप्तं पादो न 10:00 वा अय्ययो सर्व पृच्छकाः प्रतिकूल 6:00 आरब्धं 6:00 आरब्धं किन्तु स्वामिनां सन्देशः पादोन 10:00तः 11:00पर्यन्तम् अभवत् अनन्तरं रात्रौ पूजा 11:30 पूजा अभवत् स्वामिना रात्रौ पूजा कृतवन्तः वा आं नाम 8:00 तत्र शृङ्गेर्यां नियमः अस्ति खलु 8:30 तत् इदानीं किमभवत् 11:30 पृच्छकाः सर्वे क्लिष्टप्रश्नाः पृच्छवन्तः वा तिष्ठन्ति खलु स्वामिनां सन्निधिरिति कृत्वा तिष्ठन्ति अन्यत्र चेत् प्रश्नाः क्लिष्टम् अस्ति वा आचार्य क्लिष्टप्रश्नाः क्लिष्टप्रश्नाः सहजतया भवन्ति किन्तु आलोचनम् अधिकं कृतवान् तेलुगु भाषायाम् आचार्य तेलुगु अवधानं वा पद्यानि तेलुगु एव तेलुगु कानिचित् संस्कृतानि कानिचित् अति आश्चर्यम् आचार्य एकैकवारं योगः अस्माकमपि भवन्ति तथा योगाः विलम्बः
क्रियते एकैकवारं बुद्धिः कार्यं न करोति किं कुर्मः भवान् जानाति खलु आचार्य मारुतिमहोदय वा शैलजामाता उक्तवन्तः वा ललितादित्य विवाहं निश्चयमिति आम् उक्तवन्तः ते एव प्रथमं मां वदामि इति उक्त्वा उक्तवन्तः तयोः अतीव भक्तिः आम् आचार्य एतत् व्याख्यानं पठामः आचार्य कुबेरेति उष्णरश्मौ सूर्य साहसिके सूर्ये साहसिके च नायके नाम अर्थद्वयं भवति एकः साहसिकः नायकः सूर्यश्च अर्थद्वयम् उष्णकिरणाः भवन्ति युवकजनानाम् उष्णकान्तिर्भवति यौवन उष्ण्यं भवति समयं दक्षिणायनकालं संगमकालं च विलङ्घ्य अकाण्डे व्यतिक्रम्य हठात् आगत्य कुबेरगुप्तां धनपतिपालितां कृत्सितशरीरेण केनचित् रक्षितां च दिशम् उदीचीः स्त्रीलिङ्गाक्षिप्ता काञ्चिन्नायिका गन्तुं चलितुं सङ्गन्तुं च प्रवृत्ते सति दाक्षिण्यवती नायिका मुखेन अग्रभागेन वक्त्रेण च वहति इति वहः गन्धवः पचाद्याव पचादि गणे अस्ति इति कृत्वा अच् प्रत्ययः गन्धस्य वहं गन्धवहम् अनिलं व्यलीकेन दुःखेन निश्वासस्तं व्यलीकनिश्वासमिव दुःखेन निश्वासः अभवत् मया इति दुःखे वैलक्ष्ये अप्रियकार्यवस्तुनोः इति वैजयन्ति उत्ससर्ज प्रवर्तयामास स्वभर्तरि समयोल्लङ्घनेन प्राङ्गनासङ्गति प्रवृत्ते सति स्त्रियो किञ्चिद्वद दुःखान्निश्वसन्ति इति भावः अभो किम् आचार्य अत्र दाक्षिण्यात् अकिञ्चित् अकिञ्चित्त्वद्वा इति किं भवेत् दाक्षिण्यात् अकिञ्चित्त्वाद्वा अत्र मुद्रणदोषः अकिञ्चित्त्वाद्वा अकिञ्चन नाम किमपि वक्तुं न शक्यते नाम प्रियः समयम् अतीत्य आगच्छति तर्हि रात्रौ विलम्बं कृत्वा आगच्छति तर्हि स्त्रियः कष्टं भवति वा न भवति कष्टं भवति आचार्य अहं नायकः यदा कदाचिदापगच्छामि इति चिन्तयति नायकः तदा विलम्बं करोति तर्हि तत्र तत् नायकपक्षे विलम्बं कृतवान् इत्यर्थः समयविलङ्घनं सूर्यस्य विषये समयात् पूर्वमेव आगतवान्
सूर्यः समयात् पूर्वम् आगतवान्। अत्र मन्मथः कामजनितार्थं कारणात् विलम्बं कुत्र कृतवान् आचार्य? विलम्बं किमर्थं कृतवान् इत्युक्ते नायकः अन्य स्त्रियं गत्वा आगतवांश्चेत् दुःख विलम्बं भविष्यति। तत्र उत्तरा दक्षिणा इति द्वे वर्तेते नायिके वा? अत्र दक्षिणदिक् दाक्षिण्य नायकी विलम्बेन आगतम् इति दुःखं प्राप्तवती, दुःखनिश्वासः। ओहो। उत्तरायणे सति मलयानिलः प्रवृत्ता इति वाक्यार्थः। अत्र उत्प्रेक्षालङ्कारः समासोत्तरे वेयमुत्प्रेक्षानुप्रवृष्टेति समासोक्त्यलङ्कारोऽपि अस्ति। प्रस्तुते अप्रस्तुतस्य भावः भवति चेत् समासोक्तिः। अतः उत्प्रेक्षापि अस्ति, निश्वासमिव इति वचनेन उत्प्रेक्षा। नायकसूर्यस्य विषयकथनेन नायकस्य विषयः ज्ञायते इति कृत्वा उत्प्रेक्षा। समासोक्तिः। एकस्य विषयस्य प्रसक्ते अन्य विषयस्य स्फुरणं भवति तर्हि समासोक्तिः। केवल विशेषणसामर्थ्यादेव अप्रस्तुतप्रतीतौ सोत्तिष्ठते। अत्र तु दक्षिणेति विशेष्य सामर्थ्यादपि नायिका प्रतीयते। न च श्लेष एव प्रकृता श्लेषालङ्कारः भवतु इति केचन वदन्ति। श्लेषालङ्कारः अत्र नास्ति इति वदति। प्रकृत अप्रकृत विषयः उभयश्लेषे क्लिष्टविशेष्यानङ्गीकारात् तस्मात् शब्दशक्तिमूलोऽयं ध्वनिः। स च व्यलीकिनः दक्षिणस्यादिशो नायिकया सह अभेदमासादयन् अभेदलक्षणातिशयोक्ति उपजीविनीं निश्वासमेव इति वाच्योत्प्रेक्षां निर्वहति इति वाच्यसिद्ध्यङ्गभूत इति। एतत् सर्वं साहित्यविषयः। उत्तमसाहित्यविषयम् अत्र उक्तवन्तः। अस्तु आचार्य। तत् श्वः वयं चिन्तयामः। आचार्य। भवतां विलम्बः चिन्ता नास्ति आचार्य। धन्यवादः आचार्य। एकः सन्देहः अस्ति आचार्य, किञ्चित् पृच्छामि चिन्तितवान्। वदतु। इदानीं न स्फुरति। किम् अस्ति आचार्य? पुस्तकविषये वा? पुस्तकविषयं किमपि प्रश्नः समीपे नास्ति। किमपि विलम्बम् अस्ति वा आचार्य? किमपि साहाय्यम् आवश्यकं भवति? पुस्तक मुद्रण तत् कति रूप्यकाणि इति न उक्तवान् खलु आचार्य? तत् इतोपि न सिद्धं कृतवान् महोदय। सिद्धं कृतवान्, चिन्ता तस्य कार्य व्यग्रता जाता। अतः नो चेत् स्वामिनां सन्निधौ एव उद्घाटनं करणीयमिति मम उद्देशः आसीत्। किन्तु अहं किमपि साहाय्यं करोमि वा इति पृष्टवान्। नावश्यकम्, अहं करोमि इति उक्तवान् सः।
ओहो किञ्चित् सन्देहम् अस्ति आचार्य अहं विस्मृतवान् इदानीं पृच्छामि इति चिन्तितवान् किन्तु यदा स्मरति तदा पृच्छतु चिन्ता नास्ति। आम् आचार्य धन्यवादः आचार्य नमस्कारः आचार्य धन्यवादः शुभं श्वः मिलामः पुनः हाँ धन्यवादः नमस्कारः।